Please like and subscribe Tanisha's Classics and press the bell icon. Vande वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधती वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालाद्रशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषिदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनायाः। बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदालिललितोरसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापते तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टरायाः। गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूमे नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसेः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं। दिग्हस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनि विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताभिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः। स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमाम्। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। इति श्रीमच्छङ्कराचार्यकृत श्रीकनकधारास्तोत्रं सम्पूर्णम्। ॐ अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुर्ऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ जयन्तीं मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। मधुकैटभविद्रावी विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्णाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वाम् अर्चयन्तीह भक्तितः। रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखम्। रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि द्विषतां नाशं विधेहि बलमुच्चके। रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणं विधेहि परमां श्रियं। रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोरत्न निघृष्टचरणेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्ड दैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपतिसद्भाव पूजिते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचण्ड दौर्दण्ड दैत्यदर्प विनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्तजनोद्दाम दत्तानन्दोदयेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोव्रत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्या वरमाप्नोति सम्पदाम्। इति देव्या अर्गला स्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। नारद उवाच। भगवन् देवदेवेश सृष्टिस्थितिलयात्मक शतमष्टोत्तरं नाम्नां बगलाया वदाधुना। श्रीभगवानुवाच। शृण्वत्स प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं पीताम्बर्यां महादेव्याः स्तोत्रं पापप्रणाशनं यस्य प्रपठनात् सद्यो वादिमूको भवेत् क्षणात् रिपूणां स्तम्भनं याति सत्यं सत्यं वदाम्यहम्। ॐ अस्य श्रीपीताम्बराष्टोत्तरशतनामस्तोत्रस्य सदाशिवऋषिः अनुष्टुप्छन्दः श्रीपीताम्बरा देवता श्रीपीताम्बरा प्रीतये पाठे विनियोगः। ॐ बगला विष्णुवनिता विष्णुशङ्करभामिनी बहुला वेदमाता च महाविष्णुप्रसूरपि महामस्या महाकूर्मा महावाराहरूपिणी नारसिंहप्रिया रम्या वामना बटुरूपिणी जामदग्नस्वरूपा च रामा रामप्रपूजिता कृष्णा कपर्दिनी कृत्या कलहा कलकारिणी बुद्धिरूपा बुद्धभार्या बौद्धपाखण्डखण्डिनी कल्किरूपा कलिहरा कलिदुर्गतिनाशिनी कोटिसूर्यप्रतीकाशा कोटिकन्दर्पमोहिनी केवला कठिना काली कला कैवल्यदायिनी केशवी केशवाराध्या किशोरी केशवस्तुता रुद्ररूपा रुद्रमूर्ति रुद्राणी रुद्रदेवता नक्षत्ररूपा नक्षत्रा नक्षत्रेश प्रपूजिता नक्षत्रेश प्रिया नित्या नक्षत्रपतिवन्दिता नागिनी नागजननी नागराजप्रवन्दिता नागेश्वरी नागकन्या नागरी च नगात्मजा नगाधिराजतनया नगराजप्रपूजिता नवीना निरदा पीता श्यामा सौन्दर्यकारिणी रक्ता नीला घना शुभ्रा श्वेता सौभाग्यदायिनी सुन्दरी सौभगा सौम्या स्वर्णाभा स्वर्गतिप्रदा त्रिपुत्रा सकरी रेखा शत्रुसंहारकारिणी भामिनी च तथा माया स्तम्भिनी मोहिनी शुभा रागद्वेषकरी रात्रि रौरवध्वंसकारिणी यक्षिणी सिद्धनीवहा सिद्धेशा सिद्धिरूपिणी लंकापति ध्वंसकरी लंकेशी रिपुवन्दिता लंकानाथ कुलहरा महारावणहारिणी देवदानवसिद्धौघ पूजिता परमेश्वरी परानुरूपा परमा परतन्त्रविनाशिनी वरदा वरदाराध्या वरदानपरायणा वरदेशप्रिया वीरा वीरभूषणभूषिता वसुधा बहुधा वाणी ब्रह्मरूपा वरानना बलदा पीतवसना पीतभूषणभूषिता पीतपुष्पप्रिया पीत हारा पीतस्वरूपिणी इति ते कथितं विप्र नाम्नामष्टोत्तरं शतं यः पठेत् पाठयेद्वापि शृणुयाद्वा समाहितः तस्य शत्रुक्षयं सद्यो याति नैवात्र संशयः। प्रभातकाले प्रयतो मनुष्य पठेत् सुभक्त्या परिचिन्त्य पीतां द्रुतं भवेत् तस्य समस्तबुद्धिर्विनाशमायाति च तस्य शत्रुः। इति श्रीविष्णुयामले नारदविष्णुसंवादे श्रीबगलाष्टोत्तरशतनामस्तोत्रं समाप्तम्। अथ तन्त्रोक्तं देवी सूक्तप्रारम्भः। श्रीगणेशाय नमः। नमो देवे महादेवे शिवाय सततं नमः। नमः प्रकृते भक्ताय नियता प्रणता स्मतां। रौद्राय नमो नित्याय गौर्यै धात्रे नमो नमः। ज्योत्स्नाय चेन्दुरूपिण्यै सुखाय सततं नमः। कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः। नैऋत्यं भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः। दुर्गाय दुर्गपाराय साराय सर्वकारिण्ये ख्यात्यै तथैव कृष्णाय धूम्राय सततं नमः। अतिसौम्यातिरौद्राय नतास्तयै नमो नमः। नमो जगत्प्रतिष्ठाय देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्याभिधीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तै दैव्यै नमो नमः। चित्तिरूपेण या कृत्स्नमेतद्व्याप्य स्थितां जगत्। नमस्तस्यै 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 नमो नमः। स्तुतासुरे पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता। करोतु सा न शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चौद्धतदैत्यतापितैरस्माभिरिषा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः। सुमनस वन्दित सुन्दरि माधवि चन्द्र सहोदरि हेममये। मुनिगण मंडित मोक्ष प्रदायिनि मंजुळ भाषिनि वेदनुते। पंकजवासिनि देव सुपूजित सद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलि कल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदादिसमावृतपरिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मीरूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधारास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिन्धिमि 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 दुन्दुभिनादसुपूर्णमये घुम घुम घुङ्घुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मीरूपेण पालय माम्। आदिलक्ष्मि सदा पालय माम्, धान्यलक्ष्मि सदा पालय माम्, धैर्यलक्ष्मि सदा पालय माम्, गजलक्ष्मीरूपेण पालय माम्, सन्तानलक्ष्मि त्वं पालय माम्, विजयलक्ष्मि सदा पालय माम्, विद्यालक्ष्मि सदा पालय माम्, धनलक्ष्मीरूपेण पालय माम्, अष्टलक्ष्मि सदा पालय माम्। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपभये श्रीर्मादेवीर्जुषतां तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां त्वां रणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी। उपेतु मां देवसख कीर्तिश्च मनिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुद मे ग्रहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियम्। मनसः काममाकूतिं वाचः सत्यमशीमहि। पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासय मे कूले मातरं पद्ममालिनीम्। आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे। निजदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। आर्द्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दासाश्वान्विन्देयं पुरुषानहं। यः शुचिप्रयतो भूत्वा जुहुयादाजमन्वहं। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्मौरु पद्माक्षि पद्मसम्भवे त्वं मां भजस्व पद्माक्षि येन सौख्यं लभाम्यहम्। अश्वदायि गोदायि धनदायि महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे। पुत्रपौत्रधनं धान्यं हस्तश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां। धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते। वैनतेय सोमं पिबतु वृत्रः। सोमं धनस्य सोमीनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा। वर्षन्तु ते विभावरि दिवो अभ्रस्य विद्युतः। रोहन्तु सर्वबीजान्यव ब्रह्म द्विषो जहि। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्व। या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भे। नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वरां कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं तां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते। सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हर्यवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णो प्रियसखीं देवीं नमाम्यच्युतवल्लभम्। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीवर्चस्यमायुष्यमारोग्यमाविधात् पवमानं महीयते। धनं धान्यं पशुं बहु पुत्रलाभं शतसंवत्सरं दीर्घमायुः। ऋणरोगादिदारिद्र्यपापक्षुधापमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रिये जात श्रिय आनिर्याय श्रियं वयो जनितृभ्यो दधातु। श्रियं वसाना अमृतत्वमायन् भजन्ति सद्य सविता विदध्युन्। श्रिय एवैन तच्छ्रियामा दधाति सन्ततमृचा वषट्कृतं सन्धत्तं सन्धीयते प्रजया पशुभिः। य एवं वेद। ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।